हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा
मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ताः कान्तां सुदुर्लभाम्।
यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्करप्रिया तथा मां कुरु कल्याणि कान्ता कान्तां सुदुर्लभाम्। हे गौरी शङ्करार्धाङ्गी यथा त्वं शङ्कर